संस्कृत भाषा शिक्षण में आप सबका हार्दिक स्वागत है। पूर्व पाठ में हम संबोधन रूपों का अभ्यास कर रहे थे। हम इस पाठ में भी उन्हीं शब्दों का पुनरावर्तन करेंगे। नमो नमः। संस्कृत भाषा शिक्षणे भवतां सर्वेषां हार्दं स्वागतम्। पूर्वतन पाठे वयं संबोधन रूपाणि ज्ञातवन्तः, तेषां प्रयोगमपि कृतवन्तः। तेषामेव इदानीं किञ्चित् अनुवर्तनं कुर्मः। यदा कोपः भवति तदा वयं संबोधनात्मकं रूपम् उक्त्वा वाक्यानि वदामः। यथा रे मूढा भवान् कुत्र गतवान् आसीत्? रे अंधा सम्यक् आगच्छतु। एवं संबोधनं कृत्वा वाक्यानि वदामः। सामान्यतः आरंभस्तरे अकारान्त पुल्लिंग शब्दानां संबोधनात्मक रूपेण तर्जनं कुर्मः। इदानीं वाक्यानि अपि वदामः, संबोधन रूपमपि वदामः। साहाय्यार्थं पत्रकं स्थापयामि। पत्रकं दृष्ट्वा भवत्यः वाक्यानि वदन्तु। अत्र अलसः, मूढः इत्यादि अकारान्त शब्दाः एव सन्ति। अतः संबोधन रूपम् अलसा, मूढा एवं भवति। इदानीं भवत्यः रे अलसा किं कार्यं करोति? एतादृश स्वरेण तर्जयन्तु। कोपेन वदन्ति वा? भवती वदतु। रे अलसा शीघ्रं कार्यं करोतु। रे मूढा किं करोति? उत्तमम्। मराक कुत्र गच्छति? राक्षस किमर्थम् अकार्यं करोति? रे मूर्खा शीघ्रम् आगच्छतु। उत्तमम्। रे अंधा सम्यक् पश्यतु। उत्तमम्। रे दुष्ट आगच्छतु, पश्यामि। अधमा तत्रैव तिष्ठ। दुष्टा तत्रैव तिष्ठ। मतिहीना किं करोति? मंद शीघ्रम् उत्तिष्ठतु। उत्तमम्। चोरा कुत्र धावति? बधिरा न शृणोति? गर्दभ एतदपि न जानाति वा? उत्तमम्। वाचाला न वदतु। चपला सम्यक् पठतु। कीटा धावतु इतः। उत्तमम्। एतावत् पर्यन्तं भवत्यः मां तर्जितवत्यः। इत्युक्ते अकारान्त पुल्लिंग शब्दान् स्वीकृत्य संबोधन रूपं वदन्त्यः मां तर्जितवत्यः। इदानीं परस्परं तर्जयन्तु। इत्युक्ते आकारान्त स्त्रीलिंग शब्दान् स्वीकृत्य तेषां संबोधन रूपाणि उपयुज्य परस्परं तर्जयन्तु। तर्जयन्ति वा? अस्तु, तर्जयामः। भवती वदतु। सपने सम्यक् पठतु। रम्ये किं करोति? शीलते शीघ्रम् आगच्छतु। उत्तमम्। राधे कुत्र गतवती? गंगे किमर्थम् अकार्यं करोति? उत्तमम्। काव्ये सम्यक् लिखतु भोः। अरुणे शीघ्रम् उपविशतु। मूर्खे बुद्धेः उपयोगं करोतु। यदा मां तर्जितवत्यः बहु कठोरतया तर्जितवत्यः। इदानीं परस्परं बहु मन्दं सावधानतया तर्जयन्ति। किमर्थं तथा? कोपेन परस्परं तर्जयन्तु। भवती तर्जयतु। दिव्ये दूरदर्शनं न पश्यतु। उत्तमम्। अपर्णे शीघ्रम् आगच्छतु। सीते शीघ्रं भोजनं करोतु। उत्तमम्। काव्ये शीघ्रं पठतु। उषे मुखं न उद्घाटयतु। कले कक्षायां निद्रां न करोतु। उत्तमम्। अनिते विलम्बं न करोतु। दुष्टे अत्र पश्य। एतावत् पर्यन्तं भवत्यः संबोधन रूपाणि उक्तवत्यः। बहु समीचीनम्। भवतीनाम् उदाहरणम् एवमासीत्। राम तत्र किं करोति? लते किञ्चित् पठतु भोः। तदा रे दुष्टे
तत्र किं करोति? रे मूढ, भवान् कुत्र गतवान्? एवं भवतीनां वाक्यम् आसीत्। इत्युक्ते एकवचने भवतीनां वाक्यम् आसीत्। इदानीं बहुवचन संबोधन रूपाणि जानीमः। यथा बालकाः, छात्राः इत्यादीनि रूपाणि प्रथमा विभक्तेः बहुवचन रूपाणि। एतेषामेव संबोधन रूपाणि कथं भवन्ति? अत्यन्तं सुलभं। बालकाः, छात्राः इत्यादीनि बहुवचन रूपाणि प्रथम विभक्तेः। संबोधन रूपमपि एवमेव। रे बालकाः, हे छात्राः, एवमेव रूपम्। अतः एतद् अत्यन्तं सुलभम्। अतः वाक्यं कथं भवति? रे भक्ताः सम्यक् उपविशन्तु, छात्राः सम्यक् पठन्तु, मूर्खाः सम्यक् उपवेष्टुं न शक्यते वा? एवं रूपाणि भवन्ति। इत्युक्ते प्रथमा विभक्तेः रूपाणि एव बहुवचने, संबोधनेपि तानि एव रूपाणि। ज्ञातं वा? उत्तमम्। इदानीम् एतादृशानि वाक्यानि भवत्यः वदन्ति वा? अत्र प्रथमा विभक्तेः बहुवचन रूपाणि सन्ति। संबोधन रूपाणि अपि एतानि एव। अतः वाक्यं कथं भवति? भोः भक्ताः प्रसादं स्वीकुर्वन्तु। एवं वाक्यानि भवन्ति। इदानीं भवत्यः वदन्तु। वदन्ति वा? भवती वदतु। भो सज्जनाः सहकारं यच्छन्तु। भोः छात्राः वयं क्रीडामः। रे सेवकाः स्वच्छतां कुर्वन्तु। उत्तमम्। भोः तरुणाः देशभक्तिं प्रकटयन्तु। उत्तमम्। रे मूर्खाः मौनम्। भोः छात्राः वयं विद्यालयं गच्छामः। उत्तमम्। भोः जनाः सम्यक् पश्यन्तु। पुरुषाः अत्र पश्यन्तु। युवकाः क्रीडाङ्गणं गच्छन्तु। भोः अर्चकाः प्रसादं यच्छन्तु। उत्तमम्। भक्ताः मन्दिरम् आगच्छन्तु। सज्जनाः उपकारं कुर्वन्तु। छात्राः सम्यक् पठन्तु। प्रथमा विभक्ति बहुवचन रूपों के समान ही संबोधन बहुवचन के रूप होते हैं। जैसे छात्राः, बालाः, कवयः, भ्रातरः। एतावत् पर्यन्तम् अकारान्त शब्दानाम्, इकारान्त शब्दानाम्, आकारान्त शब्दानां संबोधन रूपाणि ज्ञातवत्यः। एवमेव संस्कृते नकारान्त शब्दाः सन्ति, ऋकारान्त शब्दाः सन्ति। तत्रापि विशेषतः व्यवहारे कठिन शब्दाः अपि केचन सन्ति। उदाहरणार्थं भ्रातः, भ्रातृशब्दः ऋकारान्तः, संबोधन रूपं भ्रातः। एवमेव लक्ष्मीः इति शब्दः अस्ति, ईकारान्त शब्दः। प्रथमा विभक्तौ लक्ष्मीः इति, परन्तु संबोधनं हे लक्ष्मी एवं भवति। एतादृश विशिष्ट शब्दानां संग्रहः अस्ति, तस्य विवरणं ददामि, सावधानेन शृण्वन्तु। एते विशिष्टाः शब्दाः इत्युक्ते व्यवहारे अत्यन्तम् उपयोग्याः। अतः एतेषां संबोधन रूपं सम्यक् ज्ञातव्यं। मित्रं यद्यपि नपुंसकलिङ्गं, संबोधन समये हे मित्र अत्र आगच्छतु एवं भवति। लक्ष्मीः हे लक्ष्मी अत्र पश्यतु। स्वामी प्रथमा विभक्ति रूपं, परन्तु नकारान्त शब्दः, अतः संबोधन रूपं हे स्वामिन् किञ्चित् साह्यं करोतु। पिता प्रथमा विभक्तौ पिता, ऋकारान्त शब्दः, अतः संबोधन रूपं हे पितः किञ्चित् धनं ददातु। शास्त्री
प्रथमा विभक्ति रूपम नकारांत शब्दः अतः संबोधन रूपम हे शास्त्रिन् कुत्र अस्ति हे शास्त्रिन् किं कार्यं करोति एवं भवति रूपम अम्बा विशिष्टः शब्दः राधा इति शब्दः आकारान्तः संबोधने राधे इति रूपं भवति अम्बा इति आकारान्त शब्दः परन्तु संबोधन रूपं हे अम्बा किञ्चित् क्षीरं ददातु अत्यन्तम् उपयोगकरः शब्दः दोषस्य संभवः अस्ति अतः सम्यक् सावधानपूर्वकं शृण्वन्तु हे अम्बा अहं विद्यालयं गत्वा आगच्छामि हे अम्बा उपाहारः सिद्धः वा एवम् अत्यन्तं व्यावहारिकानि वाक्यानि मातृशब्दः व्यवहारे अत्यन्तम् आवश्यकः संबोधनरूपं किं भवति किञ्चित् कठिनं हे मातः किं कार्यं कुर्वती अस्ति भवती हे मातः भवती कुत्र गच्छति हे मातः भ्रातृशब्दः हे भ्रातः कुत्र गच्छति आत्मा प्रथमा विभक्तौ रूपं नकारांत शब्दः संबोधन रूपं हे आत्मन् स्थिरतया तिष्ठ हे आत्मन् भवान् सम्यक् कार्यं चिन्तयतु एवं प्रथमा विभक्तौ रूपाणि संबोधन रूपं किञ्चित् विशिष्टं भवति जागरूकतया उपयोक्तव्यानि व्यवहारे अत्यन्तम् आवश्यकानि अतः स्मरणे स्थापयन्तु स्मरणे स्थापयन्ति वा बहु उत्तमम् महोदय श्रीमान् इत्यस्य संबोधने किं रूपम् बहु उत्तमः प्रश्नः अन्यस्य सर्वस्य संबोधन रूपम् उक्तवान् एतदेकं त्यक्तवान् सा गृहीतवती सर्वाः अपि जागरूकाः सन्ति उत्तमलक्षणं श्रीमान् इति अत्यन्तम् आवश्यकः शब्दः अतः संबोधन रूपम् अवश्यं ज्ञातव्यम् श्रीमन् कुत्र गच्छति कक्षायामपि एतस्य उपयोगः महान् भवति श्रीमन् अन्तः आगच्छामि वा श्रीमन् अद्य गृहपाठः कः इत्यादीनि वाक्यानि भवन्ति अतः इदानीं भवत्यः संबोधनरूपसहितं वाक्यानि वदन्ति वा वदन्तु श्रीमन् अद्य पाठः कः श्रीमन् परीक्षा कदा श्रीमन् क्षम्यताम् उत्तमम् श्रीमन् श्वः कदा आगच्छामि श्रीमन् गृहपाठः कः उत्तमम् श्रीमन् अन्तः आगच्छामि वा एतावता सप्तविभक्तिरूपाणि अपि ज्ञातवत्यः इदानीम् अन्यविध अभ्यासं कुर्मः एकत्र एव एकस्य शब्दस्य सप्तानामपि विभक्तिरूपाणि भवन्ति तस्य उपयोगः महान् भविष्यति इदानीम् अहं भवतीनां दर्शनार्थम् एकं पत्रकं स्थापयामि अत्र छात्रशब्दः अस्ति एषः अकारान्तः शब्दः एतस्य सप्तसु विभक्तिषु रूपाणि कथं भवन्ति इति एकत्र एव संग्रहरूपेण लिखितम् अस्ति एकवचनरूपाणि अत्र सन्ति इदानीम् एतेषां वाक्यानि अहं वदामि सावधानेन शृण्वन्तु छात्रः गच्छति हे छात्र अत्र आगच्छतु छात्रम् अहम् आह्वयामि छात्रेण सह गोविन्दः अपि गच्छति छात्राय अहं पुस्तकं ददामि छात्रात् अहं लेखनीं स्वीकरोमि छात्रस्य नाम रमेशः छात्रे विनयगुणः अस्ति एवं सप्तानामपि विभक्तीनां रूपाणि उपयुज्य वाक्यानि वक्तुं वयं ज्ञातवन्तः एवमेव श्लोकरूपेण अपि सप्तानामपि विभक्तीनां रूपाणि संगृहीतानि संस्कृतसाहित्ये दृश्यन्ते कांश्चन श्लोकान् इदानीं वयं शृणुमः
रामो राजमनिः सदा विजयते रामं रमेशं भजे रामेणाभिहता निशाचरचमूः रामाय तस्मै नमः रामान्नास्ति परायणं परतरं रामस्य दासोऽस्म्यहं रामे चित्तलयः सदा भवतु मे भो राम मामुद्धरा। एतस्मिन् श्लोके रामशब्दस्य एकवचने सप्तविभक्तिरूपाणि अपि सन्ति। तत् कथमिति इदानीं पश्यामः। रामो राजमणिः सदा विजयते। एतस्मिन् वाक्ये रामः रामः इति प्रथमा विभक्तिः। रामं रमेशं भजे रामं द्वितीया विभक्तिः। रामेण अभिहता निशाचर चमूः राक्षसानां चमूः चमूः इत्युक्ते सैन्यं निशाचर चमूः रामेण अभिहता नाशिता इत्यर्थः। रामेण तृतीया विभक्तिः। रामाय तस्मै नमः रामाय नमः रामाय चतुर्थी विभक्तिः। रामात् नास्ति परायणं परतरं रामात् अन्यः श्रेष्ठः नास्ति रामात् पंचमी विभक्तिः। रामस्य दासोऽस्म्यहं रामस्य दासः अहम् अस्मि इत्युक्ते रामस्य षष्ठी विभक्तिः अस्ति। रामे चित्तलयः सदा भवतु मे चित्तलयः रामे भवतु रामे सप्तमी विभक्तिः। भो राम माम् उद्धर राम मम उद्धरणं करोतु राम संबोधनं राम इति। एवं बहु उत्तमतया रामशब्दस्य सप्तविभक्तिरूपाणि अपि एकत्र संगृहीतानि सन्ति। जायते मद्यपानात् चित्ते भ्रान्तिः जायते मद्यपानात् भ्रान्ते चित्ते पापचर्यामुपैते भ्रान्ते चित्ते पापचर्याम् उपैते पापं कृत्वा दुर्गतिं यान्ति मूढाः पापं कृत्वा दुर्गतिं यान्ति मूढाः पापं कृत्वा दुर्गतिं यान्ति मूढाः तस्मान्मद्यं नैव पेयं न पेयम् तस्मान्मद्यं नैव पेयं न पेयम् नैव पेयं न पेयम् तस्मान्मद्यं नैव पेयं न पेयम् चित्ते भ्रान्तिर्जायते मद्यपानात् भ्रान्ते चित्ते पापचर्यामुपैते पापं कृत्वा दुर्गतिं यान्ति मूढाः तस्मान्मद्यं नैव पेयं न पेयम्। एतस्मिन् सुभाषिते सुभाषितकारः सरलैः शब्दैः
मद्यपायिनां कृते एकम् उपदेशं ददाति। मूढाः मद्यपानं कुर्वन्ति, तस्मात् कारणात् बुद्धेः नियन्त्रणं नष्टं भवति। तत्कारणतः ते अकार्यं कुर्वन्ति, पापाचरणं कुर्वन्ति, अन्यान् निन्दन्ति, अन्यान् पीडयन्ति, चौर्यं कुर्वन्ति, असत्यं वदन्ति, एवं कुकार्यमग्नाः भवन्ति ते। पापाचरणकारणतः तेषां गतिः अधोगतिरेव। एवं मद्यपानात् चित्तभ्रान्तिः, चित्तभ्रान्तितः कुकार्यं, कुकार्यतः अधोगतिः। अतः मूढाः जनाः कदापि मद्यपानं नैव कुर्वन्तु, नैव कुर्वन्तु, नैव कुर्वन्तु। सुभाषित का अर्थ, मद्यपान करने से मनुष्य की बुद्धि भ्रष्ट हो जाती है। ऐसी स्थिति में वह पाप कार्य करने लगता है। पाप करने से उसकी दुर्गति होती है, उसे नाना प्रकार के दुखों का सामना करना पड़ता है। इसीलिए मनुष्य को मद्यपान नहीं करना चाहिए। पूर्वं कश्चन राजकुमारः आसीत्। सः बहु उद्धतः आसीत्, सर्वदा अन्यान् निन्दति स्म, कटुवचनानि वदति स्म। तस्मात् कारणात् तस्य राज्यस्य जनाः बहु खिन्नाः आसन्। राजकुमारः एवम् अस्ति खलु इति। महाराजः अपि बहुधा उपदेशं कृतवान्, कोपवचनानि न वदतु, मृदुलैः व्यवहारैः जनान् तोषयतु इति तदा तदा वदति स्म। तथापि राजकुमारः स्वव्यवहारं न परिवर्तितवान् एव, कटुवचनानि वदति स्म। तस्मात् खिन्नः महाराजः भगवतः बुद्धस्य समीपं गतवान्। पुत्रस्य एतादृशं व्यवहारं भगवन्तं बुद्धं निवेदितवान्। बुद्धः चिन्ता मास्तु इत्युक्तवान्। तदा महाराजः भगवन्तं बुद्धं पृष्टवान्, भवान् केन प्रकारेण मम पुत्रस्य व्यवहारं परिवर्तयति इति। तदा बुद्धः उक्तवान्, परिणामविषये भवान् चिन्तां न करोतु, अहं कथञ्चित् तस्य स्वभावं परिवर्तयामि, भवान् तं मम समीपं प्रेषयतु इति। सन्तुष्टः सन् महाराजः प्रतिगतः। पुत्रं भगवतः बुद्धस्य समीपं प्रेषितवान्। भगवान् बुद्धः राजकुमारम् उक्तवान्, भोः, पुरतः वृक्षः दृश्यते खलु, तस्य वृक्षस्य कानिचन पर्णानि आनयतु इति। राजकुमारः पर्णानि आनीतवान्। बुद्धः तं सूचितवान्, पर्णानि खादतु इति। राजकुमारः पर्णानि खादितवान्, परन्तु तानि पर्णानि तिक्तानि आसन्। अतः कोपेन राजकुमारः स्वमुखतः तानि पर्णानि क्षिप्तवान्। कोपेन परशुं गृहीत्वा वृक्षस्य समीपं गतवान्, वृक्षं छिन्नवान् एव। पुनः सः पुत्रः भगवतः बुद्धस्य समीपम् आगतवान्। बुद्धः तं विचारितवान्, भोः, वृक्षं किमर्थं कर्तितवान् इति। तदा राजकुमारः उक्तवान्, भोः, वृक्षस्य पर्णानि तिक्तानि, यदि एषः वृक्षः वर्धते तर्हि विषमेव ददाति जनेभ्यः, एतादृशः विषवृक्षः प्रपञ्चे एव न भवतु, अतः तम् अहं समूलं कर्तितवान् इत्युक्तवान्। तदा बुद्धः वदति, भोः पुत्रका, भवानपि अन्यान् कटुवचनैः निन्दति, जनाः तत् श्रुत्वा खिन्नाः भवन्ति, तेपि चिन्तयन्ति एषः बालः बहु कटुवचनानि वदन् अस्ति, एषः अग्रे उत्तमफलं तु न ददात्येव, एतस्य
इदानीमेव निवारणं करणीयम् इति चिन्तयित्वा ते यदि भवतः निवारणार्थं भवतः मारणार्थं यदि चिन्तयन्ति भवतः गतिः का भवेत् एतद्विषये चिन्तितवान् वा? तदा राजकुमारः गम्भीरः जातः। सः स्वदोषं ज्ञातवान्। सः भगवन्तं बुद्धं क्षमां प्रार्थितवान्, गृहं प्रति गतवान्। तदनन्तरं कदापि कटुवचनैः जनान् न निन्दितवान्। अन्ते सः अत्युत्तमः महाराजः संवृत्तः। कथायाः अर्थं ज्ञातवन्तः खलु? धन्यवादः। नमो नमः। इसी के साथ ये पाठ समाप्त होता है। अगले पाठ में हम फिर मिलेंगे। तब तक धन्यवाद।